స్టార్ట్. అందరికీ నమస్కారం. నా పేరు అనీష్. మా అమ్మ పేరు శ్వేత. మా డాడీ పేరు రాజు. నేను ఫోర్త్ చాప్టర్ చెప్పబోతున్నాను. అథ చతుర్థోऽధ్యాయः జ్ఞానయోగः. శ్రీభగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః. సకాలే నేహ మహతా యోగో నష్టః పరంతప. స ఏవాయం మయా తేద్య యోగః ప్రోక్తః పురాతనः. భక్తోऽస్తి మే సఖా చేతి రహస్యం ह्येतदुत्तमम्. అర్జున ఉవాచ अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् त्वमादौ प्रोक्तवानिति. श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप. अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्. परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे. जन्म कर्म च मे देयम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन. वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः. ये यदा मां प्रपद्यन्ते तांस्तदेव भजाम्यहम्. मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः. क्षिप्रं हि मन्यसे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः. तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्. न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते. एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः. तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्. कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः. कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत्. यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः. त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः. निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्. यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते. गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते. ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना. दैवमेवापरे यज्ञं योगिनः परिपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति. श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान्यन्ये
ఇంద్రియాగ్నిషు జుహ్వతి సర్వాణీంద్రియకర్మాణి ప్రాణకర్మాణి చాపరే ఆత్మసంయమయోగాగ్నో జుహ్వతి జ్ఞానదీపితే ద్రవ్యయజ్ఞాస్తపో యజ్ఞాః योगयज्ञासरापरे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तदा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपारे अपारे नियताहाराः प्राणां प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतमुजः यान्ति ब्रह्म सनातनं नायं लोकोऽस्ति यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविध यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्युतान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाजज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पाद ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेय सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि शेषेण दक्षिषात्मन्यदो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यदेधांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः स यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्त्यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं మళ్ళీ बहुविध చెప్పు మళ్ళీ చెప్పు మళ్ళీ అదొకసారి చెప్పు. అగ్నిష్ట శ్రద్ధ ధానష్ట ఒకసారి చెప్పు. अज्ञाश्च श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्त्यज्ञस्य कुतोऽन्यः నాయం कुरु లోకోస్తిన పరహ. नायं लोकोऽस्ति न परः कुतोऽन्यः कुरु सत्तम న సుఖం సంశయాత్మనః. न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृष्टं ज्ञानासिनात्मनः चित्त्वेनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अथ చాప్టర్ चतुर्थ ఏంటిది? జ్ఞానయోగో నామ. ज्ञानयोगो नाम चतुर्थोऽध्यायः ఉమ్, జయ గురుదత్త. ఇది ఈ 30 శ్లోకం చూసావా? అపారే కాదు, అపరే నియతాహారాహ. అపరే నియతాహారాహ. అలాగే 31 లో యాంతి బ్రహ్మాను విడగొట్టకూడదు. యాంతి బ్రహ్మ సనాతనం కలిపి చెప్పాలి. యాంతి బ్రహ్మ సనాతనం. నెక్స్ట్ లాస్ట్ 41 లో యోగ సన్యస్త కర్మాణం. కర్మాణం కాదు, కర్మాణం. ఓకేనా? ఓకే గుర్తుపెట్టుకోనా? మ్యామ్